ଏଇ କଥା କହିବି ଯେ କହିବି ଖାଇକି। हरी बोला, हरी बोला, हरी हरी बोल मणिमा, जय जय। हरी बोला, हरी हरी बोल मणिमा, हरी। राधे राधे, जय जगन्नाथ, जय श्री जगन्नाथ। हरि बोल, हरि बोल, हरि हरि बोल, हरि बोल, हरि हरि बोल। भद्रं कर्णे ददायुः, स्वस्ति न इन्द्रो बृहस्पतिः, स्वस्ति न पूषा विश्ववीराः, स्वस्ति नस्तारिभ्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्तथास्तु। नमस्ते गणपतये, त्वमेवं प्रत्यक्षं तत्त्वमसि, त्वमेवं केवलं कर्तासि। चं अवपश्चातात्, अवपुरस्तात्, अवतरोतात्, अवतोर्ध्वातात्, सर्वोत्तमं पाहि पाहि त्रयात्मकः, त्वं योगेन ध्यायन्ति नित्यम्, त्वं ब्रह्मा त्वं विष्णुस्त्वरुद्रस्त्वमिन्द्रस्त्व अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो। गणादिपूर्वमोचार्य वर्णादिस्तदनन्तर अनुस्वारः परतर अर्धेन्दुलसितं तारेण रुद्धम्, एतत्तव मनुष्यरूपम्, अकारपूर्वरूपं, मकारमध्यमरूपम्, अनुस्वारस्यान्त्यरूपं, बिन्दुरत्तररूपं, नादसन्धानं, संहिता सन्धि सैषा गणेकविद्या गणकर्षिणि तद्गायत्री छन्दं गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रथजं वरदं हस्ते बिभ्राणं मुषिकध्वज, रक्तलम्बोदरं शूर्पं कर्णकरक्तवाससं, रक्तगन्धानुलेपुङ्गे रक्तपुष्पे सुपूजितं, भक्तानुं कम्बिनं देव जगत्कारणमुच्चितम्, आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषः परा। नमो भ्रातपतये, नमो गणपतये, नमः अमृतं गमयम्। ॐ शान्तिः शान्तिः शान्तिः। जय जय श्री जगन्नाथ, जय श्री जगन्नाथ।